कराग्रे दधतमुरगकक्षं चन्द्रचूडं त्रिनेत्रं विधितविविधभूषं दक्षिणामूर्तिमीडे स्तुमस्त्वां वाचमव्यक्तां हिमकुन्देन्दुरोचिषां कदम्बमालां बिभ्राणाम् आपादत्तललम्बिनीम् अनाद्यन्तोपराधीनस्वाधीनभुवनत्रयः जयत्यविरतो व्याप्तविश्वः कालो विनायकः। प्रपंचसारतंत्रे पूर्वोक्तलक्षणोपेतं शुभं दृष्टिमनोहरम् एवं कृते षड्गुणिते मंडले सुमनोहरे प्राग्वत् संकल्प्य कलशम् अर्चयेत् सुसमाहितः। पूर्वोक्तलक्षणोपेतः ह्यस्तने यदस्माभिः मण्डलस्य चक्रस्य वा लक्षणम् अधिगतं तत्र त्रिदेवानाम् और अष्टशक्तीनाम् अष्टमातृकानां ब्रह्मादिमातृकानाम् और विजयादि नवशक्तीनां यद्मण्डलं विलिख्यते तस्य षड्गुणिते मण्डले कृते कृत्वा तस्मिन् तस्मिन् प्राग्वत् संकल्प्य पुनः संकल्प अर्थात भुवनेश्वरी ऐं ह्रीं श्रीं भुवनेश्वर्यै नमः और भुवनेश्वरी मातुः प्रीत्यर्थं किमपि पूजा अर्चनादिकं निवर्तयिष्ये इति संकल्पादिकं कृत्वा कलशम् अर्चयेत् सुसमाहितः। कलशस्य अर्चनं पूर्वमेव व्याख्यातम्। अभ्यर्च्य पीठं नवशक्तिकान्तम् अंगानि बीजे सुचषट्सु भूयः गायत्र सावित्र सरस्वतीश्च यजेदथ श्रीरतिपुष्टिसंज्ञः। ब्रह्माणमथ च विष्णुं महेश्वरं धनद मदनगणनाथान् अभ्यर्चयेत् षट्सु अपि वह्नेः कोणेषु तद्बहिः क्रमशः। एवं पीठार्चनां विधाय आधारशक्तीनां नवशक्तिकान्तम् अंगानि बीजेषु षट्सु भूयः बीजेषु राम ह्रीं ब्रूं इत्यादि षड् बीजेभ्यः तत्र अभ्यर्चनं विधाय गायत्री सावित्री सरस्वती श्री रति पुष्टि कथि जाता गायत्री सावित्री सरस्वती रति श्री रति पुष्टि एवं षण्णां नवशक्तिकानां ब्रह्माणमथ च विष्णुं महेश्वरं ब्रह्मा विष्णुः महेश्वरः धनदः कुबेरः मदनः कामः गणनाथः गणेशः। षट्स्वपि वह्नेः कोणेषु षट्सु कोणेषु एतान् अर्चनं कुर्यात् अभ्यर्चयेत्। तस्य बहिः षट्कोणेषु क्रमशः अनंग कुसुमा अनंग कुसुमा कुसुमातुरा अनंग मदना मदनातुरा गौरी गगना अनंग गगना अनंग पद्मा शशिरेखा एतेषाम् अष्टदेवीनां द्विषट् प्रतिदलं प्रतिपूज्य एकैकस्मिन् द्वे द्वे कृत्वा एतेषां प्रतिदले पूजनं विधाय शक्तिसदबाह्यतो यजतु मातृगणं क्रमेण इंद्रादिकान् बहिरतश्च तदायुधानि सम्पूज्य पूर्वविधिना अमुथा अभिषिञ्चेत। तत्र भुवनेश्वरी कल्पं भुवनेश्वरी यन्त्रं विलिख्य तत्र अंगदेवतान् अनंग कुसुमा इत्यादि अनंग कुसुमा अनंग कुसुमातुरा अनंग नित्या अनंग मदनातुरा इत्यादीनाम् और पद्मा भवप्रवदिनी शशिशेखरा इत्यादीनां सह तेषां द्वे कृत्वा षड्दलेषु एतेषां पूजनं विधाय मध्ये स्थितं तद्बहितः मातृकागणं ब्राह्म्यादि अष्टमातृकाणां तस्य परितः इंद्राग्नियमनिरिति वरुणो वायु सोम कुबेर ईशान ब्रह्मानन्त एतान् तदायुधानि आयुधानि किं इंद्रस्य वज्रः अग्नेः शक्तिः यमस्य किं भवति खड्गः निरदेः दण्डः वरुणस्य पाशः वायोरङ्कुशः और अस्य कुबेरस्य यदि कुबेरपक्षे गदा और सोमपक्षे शंखः ईशानस्य शूलं ब्रह्मणः कमण्डलु अनन्तस्य कमलम् एवं चक्रं वा एवं अभिषिच्य संपूज्य अथाभिषिञ्चेत शिष्यम् अभिषिञ्चेत। यो मुमर्जयति मुख्यविधानं सिद्धशक्तिरपि संजपहो मयि सश्रियो निलयनं त्रिदशानां वन्द्यतां व्रजति विष्णुसमानः। यह एवं विधम
मण्डलं निर्माय तस्य अर्चनां कृत्वा तस्मिन् स्थितेन कलशोदकेन अभिषेकादिकं करोति। सः मुख्यविधानं सिद्धशक्तिः अपि संजपहोमे जपेन होमे स जपः रेल्लेखायाः होमः तत् अक्षरसङ्ख्या 32,00,000 जपेन तदङ्गत्वेन दशांशहोम दशांशतर्पणं दशांशमार्जनम् इति रीत्या सश्रियो निलयनं स भवति लक्ष्म्याः निकेतः एव जायते। त्रिदशानां वन्द्यतां देवापितं नमस्यन्ति। तत्र लिखितं सौन्दर्यलहर्यां किमाश्चर्यं तस्य तृणेन समृद्धिं तृणयितो महासम्मरताग्निर्विरचयति नीराजनमिति। एवं त्रिदशानां वन्द्यतां व्रजति कः भवति विष्णुसमानः विष्णुरेव अपरः जायते। तो एतावता भगवत्याः भुवनेश्वरी अम्बिकायाः बीजमन्त्रस्य अनुष्ठानं तस्य घटस्थापनादिकम् और तेन वारिणा अभिषेकादीनां महात्म्यम् उक्तम्। षड्गुणितविधाने षट्कोणन्यासे प्रथमं गायत्र्यादिषट्कं न्यसित्वा एष्वेव कोणेषु ब्रह्मादिकम् अपि तत्र विवरणकारेण प्रपञ्चसारविवरणकारेण अपि अस्य बहुविस्तरः न कृतं, यतो हि अत्र केवलम् अनुष्ठेयपक्षः एव अत्र प्रमुखं वर्तते। तदनन्तरम् अथ वक्षे संग्रहतो 12 गुणिताख्यमहायन्त्रवरं सम्पूज्य येन शक्तिं भुङ्क्ते भुक्तेर्मुक्तेर्व्रजन्नरो अनुभवम्। यथा पठ्यता व्यावृत्यावीत शक्तिः। जी, एकादशः पटलः आरब्धः। एवम् अथ वक्षे संग्रहतो 12 गुणिताख्यमहायन्त्रवरं सम्पूज्य येन शक्तिं भुक्तेर्मुक्तेर्व्रजेन्नरोऽनुभवम्। व्याहृत्यावीतशक्तिज्वलनपुरयुगद्वन्द्वसन्ध्युत्थशक्त्या वीतं कोणात्तदुर्बीजकमनु च गायत्रीमन्त्रम् आग्नेयावीतमरणवृतमनुविगतैर्भूपुराभ्याञ्चरन्धे क्षौं चिन्तारत्नकं 12 गुणितमिदं यन्त्रमिष्टार्थदायी। पूर्वोक्तमानक्लृप्ता मन्त्री त्रितयं विलिख्य वृत्तानां विलिखेदन्तर्वर्तुलमनु शक्तिं स्पष्टबिन्दुनिष्ठानाम् 12 मध्यमवर्तुलरेखाया बहिरालिखिच्च शक्तीनां हिरण्यम वरुण धनाधिपदिक्षु द्वे द्वे च ताः क्रमेण स्युः। ईशाग्निनिरतिर्मरुतां दिक्ष्वेकैकं विलिख्य भूयश्च बीजान्तरालनिर्गतशूलाङ्कितकोणषट्क युगमग्नेः मण्डलयुगयुगलं स्याद् स्पृशदान्तरितवर्तुलं विशदं शक्तिं प्रवेष्टयेच्च प्रतिलोमव्याहृतिभिः अन्तस्थम्। रविकोणेषु दुरन्तां मायां विलिखेदथात्र बिन्दुमतीम् एकैकान्तरितास्ताः परस्परं शक्तयश्च सम्बद्ध्युः। दुरन्तां किम्? दुरन्ताम् अत्र व्याख्यायां सम्पदः दुः भवति। दुरन्तां मम माया दुरत्यात् नहि। रविकोणेषु 12 कोणेषु दुरन्तां दुः अन्तं यस्य विलिखेद अथ अत्र बिन्दुमतीं दुरन्तां मायां लिखेत्। दुगारं तस्य उपरि बिन्दुं दत्वा दुर्गाम्बिकायाः बीजमन्त्रं भवति, अर्थात् दुं बीजं लिखेत्। एकैकान्तरिताः ताः परस्परं शक्तयश्च सम्बध्युः। तत्र श्रीबीजप्रधान षड्गुण पूजया प्राप्तविभूतेः पुरुषस्य दुर्गाबीजप्रधानं रक्षायां प्रशस्तं विधानमुच्यते। तो श्रीबीजप्रधान षड्गुणपूजितायाः षड्गुणपूजया किं भवति? यत्पुराया यस्य पूजायाः प्रसङ्गः आगतः तेन विभवः भवति, वैभवं भवति। एवं प्राप्तविभवस्य किं करणीयं? योगक्षेम इति प्राणापानौ। योगः किं? प्राप्तस्य अप्राप्तस्य प्राप्तिः। अप्राप्तस्य प्राप्तिः योगः। प्राप्तस्य रक्षणं क्षेमः। तो अप्राप्तस्य प्राप्तिर्भवति श्रीबीजप्रधान
षडङ्गुणितेन विभूतिः प्राप्यते। तस्य रक्षणार्थं किं? दुर्गाबीजम्। दुर्गाबीजप्रधानं रक्षायां प्रशस्तं विधानम् उच्यते मुक्तेः प्रणवयोग। तत्र किम् अनेन किं प्राप्तं? मुक्तेः मोक्षार्थं प्रणवस्य योगः, श्रीबीजप्रधानत्वात् विभूतेः प्राप्तिः, दुर्गाबीजप्रधानत्वात् प्राप्तस्य विभूतेरक्षणम्। भवनं विभूतेः रक्षणं दुर्गा विभूति यद् श्रीबीजादि अनुष्ठानेन यत् प्राप्तं विभूतिः विभवः प्राप्तं तस्य रक्षणम् अपि स्यात्। जी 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 विभूतिः प्राप्तं देवतादिभ्यः भगवत्या आराधनया विभूतिः प्राप्तं जी न वा? जी किन्तु तत्र शुम्भनिशुम्भादिभ्यः सर्वम् अपहृतं। जी स्वर्गान् निराकृताः सर्वे तेन देवगणा भुवि सर्वे देवगणाः भवेत्। सर्वे देव विचरन्ति यदा मर्त्या महिषेण दुरात्मा। महिषेण दुरात्मना महिषासुरेण सम्पूर्णम् अपहृतं। तो केवलं विभूतिः प्राप्तिरेव तावत् नास्ति पुरुषार्थः, किन्तु तस्य रक्षणम् अपि। तत् रक्षणार्थं दुर्गाबीजप्रधानं रक्षा भवति। अत्र भवता ये नेत्रतन्त्रम् अधीतं किम्? नेत्रतन्त्रं नाधीतं स्वामिपाद। नेत्रतन्त्रे अस्माभिः रक्षा एव दीक्षा भवति। जी नेत्रतन्त्रे एकं वाक्यं वर्तते, तत्र रक्षा एव दीक्षा। जी एवं आदौ विभूत्यर्थं श्रीबीजप्रधानषड्गुणपूजया, तदनन्तरं तस्य प्राप्तस्य विभूतिरक्षणार्थं दुर्गाबीजप्रधानं रक्षाप्रशस्तं विधानम् उच्यते। मोक्षार्थं तु प्रणवयोगः। प्रणवः सर्ववेदानां सारभूतः प्रचक्षते, तेन चित्तसमाधानं मुमुक्षूणां विधीयते। प्रणवस्य मोक्षः इति मोक्षपुरुषार्थीनां कृते प्रणवः प्रयुज्यते। यच्चक्रकालातीतं तदपि ओङ्कारे एव। जी यद्भूतं भवद्भविष्यति सर्वोङ्कारे एव, यच्चान्यत्र कालातीतं तदप्योङ्कारे। व्याहृत्यावीतशक्ति प्रतिलोमसप्तव्याहृति वेष्टितमध्यशक्ति। प्रतिलोमसप्तव्याहृति आवीतव्याहृतया भवन्ति सत्यं जनः तपः महा स्वः भुवः भू प्रतिलोमसप्तव्याहृतया ताभिर्वेष्टितः सत्यं जनः महा स्वः भुवः भू इत्यनेन वेष्टितः मध्यशक्ति दुकारम् कोणात् दुर्बीजकम्। तत्र सानुस्वारः 12 कोणानाम् अवशिष्टांशे लिखितदुर्गाबीजम् अन्तर्गतांशे लिखितमायाबीजं च इत्यर्थः। तो मध्ये कथं भवति स्वामिपाद? किं माया अग्रे वक्षति, मध्ये हृल्लेखः, परितः दुर्गाबीजं मायाबीजं, मध्ये हृल्लेखः। 12 कोणानाम् अवशिष्टांशे 12 कोणेषु सप्तकोणेषु किं लिखितं? व्याहृतया सत्यं तपः जनः महा स्वः भुवः भू। कति अवशिष्टानि? षट्कोणेषु अवशिष्टेषु मायाबीजं लिखितम् अन्तर्गतांशे लिखितमायाबीजं। तत्र हृल्लेखः षड्वारं लिखितम्। कपोलयोः गायत्र्यक्षरद्वयं प्रतिलेखमतो लेख्यम्। तो कपोल तो ये एकस्तु तत्र त्रिकोणस्य उभयोः पार्श्वे शक्तिवेष्टनात् बहिराग्नेयापि प्रतिलोमेन आवीतम् अनुविगत वर्णवेष्टनपूर्ववत्। पुरा यथा व्याख्यातं तथैव आग्नेयकोणेऽपि एवमेव लेखनीयम्। कपोलयोर्गायत्र्याक्षरद्वयं प्रतिलेखमतो लेख्यम्। गायत्र्याः अक्षरद्वयं कपोलयोः गायत्री अक्षरद्वयं प्रतिलोमतो लेख्यम्। तत्र गायत्री सावित्री सरस्वती यद्वा गायत्री अक्षरद्वयं गायत्र्याः अक्षरद्वयं तत्र मन्ये गायत्र्या कपोलयोः गायत्र्यक्षरद्वयं प्रतिलोमतो लेख्यम्। अर्थात् आग्नेया वीतमरणं वृतमनु विगतैर्भूपुराभ्यां च रन्ध्रे श्रौञ्चिति स्वशरीरे यद्वा यन्त्रे अस्य रन्ध्रे
क्षरौं चिन्तारत्नकं द्वादशगुणितमिदं यत्नमिष्टार्थदायि। पूर्वोक्तं मानं प्रप्तिया मन्त्री तृतयं विलिख्य वृत्तान् विलिखेदन्तरवर्तुलमनुं शक्तिं स्पष्टबिन्दुनिष्ठानाम्। वर्तुलत्रयं लिखित्वा तस्य मध्ये शक्तिबीजं स्पष्टबिन्दुनिष्ठानां वर्तुलानाम् अभ्यन्तरे शक्तिबीजं स्पष्टतया लिखेत। द्वादशमध्यवर्तुलरेखायाः बहिर्लेखच्च शक्तीनां हरियमवरुणधनादि दिक्षु द्वे द्वैताः क्रमेण स्युः। तो इत्र ये कपोले यत् वर्तते तन्मन्ये यन्त्रस्य यद्वा भुक्ते महायन्त्रपरं सम्पूज्य तेन शक्तिम् अत्र यतोहि सम्पूर्णं रन्ध्रे आग्नेयावीतवर्णं मृतमनुविगतैः बहुपुराभ्यां च रन्ध्रे क्षरौं चिन्तारत्नं द्वादशगुणितं चिन्तारत्नकं ह्रीं बीजं द्वादशवारं यन्त्रम् इष्टार्थ यन्त्रस्य द्वादशवारं परितः लिखेत्। रन्ध्रम् इति मण्डल एव रन्ध्रादिकं परिकल्प्य लिखेत्। एवम् अस्य संगतिः भवति। तो गायत्र्याः कपोलयोः गायत्र्यक्षरद्वयं प्रतिलोमतो लेख्यम्। गायत्र्याः अक्षरद्वयं प्रतिलोमतो लेख्यम् अर्थात् गायत्र्याः प्रति कपोलयोः यन्त्रस्य तत्र उभयपार्श्वे कपोलयोः अक्षरद्वयं प्रतिलोमतो लेख्यं। प्रतिलोमतो गायत्र्या अक्षरद्वयम् अत्र भविष्यति दयादजो प्रणो यो योधि हेमधि स्यवदीर् दयादजो प्रणो यो योधि हेमधि स्यवदीर्घोभ ण्यर्रेर्व तु सा वि रेर्व तु वि सा तु वि सा। एवं कति अक्षराणि भवन्ति? 24 अक्षराणि। द्वि कृत्वा द या तया दजो द्व्यक्षराणि, प्रणो 3 अक्षराणि, दयादजो प्रणो यो योधि यो यो द्व्यक्षरं यो योधि। एवं द्वि कृत्वा प्रतिलोमतः गायत्र्याः अक्षराणि न्यसेत्। शक्तिवेष्टनात् बहिराग्नेयानां प्रतिलोमेन आवीतम् अनुगतवर्णवेष्टिनं पूर्ववत्। जी। अस्य पद्यस्य व्याख्या पूर्वोक्ता इति। मंत्री स्थानशोधनादि मंत्रस्य अस्य अन्यथा भी अर्थः लगति, किन्तु पञ्चविवरणसारकारेण स्पष्टतया न लिखितम्। अच्छा, अन्यत्वं पार्श्वे वर्तते, अत्र अवलोकयामः। सप्तम दशमः पटलः चलति किम्? 11 स्वामिपदः। एकादशः। जी। अत्र एवम् अस्य व्याख्या वर्तते, अवलोक्य। ये यन्त्रम् ईदृशं भविष्यति। मध्ये प्रणवः ह्रील्लेखः वा परितः सप्तव्याहृतयः चक्राकारेण तस्य अग्रतः किं वर्तते? व्याहृतीनाम् अग्रे वर्तते अतो व्याहृतिः। अत्र व्याहृति द्वि अक्षराणि व्याहृति गायत्र्या द्वि अक्षराणि ह्रील्लेखयानन्तरितं वर्तते प्रतिलोमेन, यथा अत्र वर्तते। अस्य उपरि अस्य यन्त्रस्य अत्र किं ये प्रतिलोमेन अवलोक्यते। भवता द्रष्टुं शक्यते भोवी? जी स्वामिपदः, दृश्यते स्वामिपदः। हाँ, एवं यन्त्रस्य ये प्रथमे विवहतेन तस्य परितः सत्यं तपः जनामा स्वा भुवा भू तस्य परितः गायत्री विपरीतेन तया ह्रीं दचो ह्रीं दया दचो प्रणो ह्रीं यो ह्रीं धी
धी ही ह्रीं एवं विपरीतेन यत् यथा अस्मिन् विवरणकारेण लिखितं तथा अत्र नास्ति कश्चित् भिन्नम् एव 12 गुणित यन्त्रम् एवं भवति। तो अस्य संक्षेपतः अर्थः एवं भवति यत् सर्वादौ ह्रीङ्कारः विलिख्य तदनन्तरं 12 कपोल नाम 12 कपोल अर्थात् अस्य 12 कोष्ठेषु अक्षरप्रतिलोमक्रमेण तदनन्तरं शक्तिवेष्टेन लेखया वेष्टनं कृत्वा तदनन्तरं त्रिष्टुप् मन्त्रं लिखित्वा अत्र त्रिष्टुप् मन्त्र इत्यनेन त्रिष्टुप् मन्त्रं भवति जातवेदसः। त्रिष्टुपमन्त्रेण तस्य परितः त्रिष्टुपमन्त्रं विलिखेत् तदनन्तरं प्रतिलोमक्रमेण क्षकारम् आरभ्य अकारपर्यन्तम् आवेष्टनं कृत्वा भूपुरत्रये नृसिंहस्य क्षरौं बीजं तदनन्तरं बहिरथषोडशपत्रं वृत्तविचित्रं राशिवीथियुतं विरचय्य मण्डलं पुनरत्र यथोक्तं निधापयेत् कलशं निधापयेत् कलशम्। अच्छा अब एतावता तस्य कलशं तत्र तस्योपरि कलशस्थापनं क्रियते मण्डलं विलिख्य। कपोल इति कपोलयो नहीं किन्तु मूर्ध्नि तत्र रन्ध्रे भी नहीं रन्ध्रे नाम बिन्दौ कपोल नाम पार्श्वतः परितः कोष्ठेषु आदौ वङ्गा वर्णमनुरिल्लेखकाद्यश्चतस्रौ एको वर्तते पठ्यताम् यथा मया पठ्यते तथा भवता पठ्यते। आदौ आदौ वङ्गा वर्णमनु पठ्यताम् आद- आदौ अङ्गा वर्णमनु हृल्लेखकाद्याश्चतस्रौ हृल्लेखिकाद्याश्चतस्रो ब्रह्माद्या षोडश च विकृतिर्द्वन्द्वसङ्ख्याः क्रमेण पठ्यतां पठ्यतां ब्रह्माद्या षोडश च विकृति। पठामि स्वामी आम् श्रूयते मम ध्वनिः श्रूयते। आमां ब्रह्माद्या षोडश च विकृति पठ्यतां द्वन्द्वसङ्ख्याः क्रमेण सार्धं भूयश्चतस् पठ्यते ओ भविवट्। मार्गे भार्गे अच्छा चल चल विकृति द्वन्द्व संख्या क्रमे आगच्छति सार्धं भूयश्चतुस्रिभिरधो षड्भिः षष्टिभिर्लोकपालैः वज्राद्यैरष्टमपि सम् अभ्यर्चयेत् भक्तिनम्रः भक्तिनम्रः इति भुवनेश्वरी देवतायाः आवरणानि पीठशक्तीनाम् अविधानानि काली विकराली च कराली विकराली च उमादेवी सरस्वती दुर्गा शची उषा लक्ष्मी श्रुतिः स्मृति धृति तथा श्रद्धा मेधा मति कांति रार्या षोडश शक्तयः विद्या ह्री पुष्टयः प्रज्ञा सिनी वाली पुष्टः सर्वादो भुवनेश्वर्याः आवरणदेवता ब्राह्मयादीनाम् और लोकपालानाम् अस्त्राणि तदनन्तरं तस्य बहितः बहिरात् काली विकराली इत्यादि षोडशशक्तीनां पूजनं कुर्यात्। तदनन्तरं तस्याः परितः 32 शक्तयः विद्या ह्री पुष्टिः प्रज्ञा इत्यादि 12 शक्तीनाम् अर्चना क्रियते। कादा शक्तयः पठ्यताम् विद्या ह्री पुष्टयः प्रज्ञा विद्या ह्री पुष्टयः प्रज्ञा सिनी वाली कुहुस्तथा रुद्रवीर्या प्रभानंदा पोषणी कृद्विदा शुभा कालरात्रिर्महारात्रिर्भद्रकाली कपालिनी विकृतिर्दंड मुंडिन्यौ सेन्दुखंडाशिखंडिनौ निशुंभशुंभमथिनी महिषासुरमर्दिनी इंद्राणी चैव रुद्राणी शंकरार्धशरीरिणी नारी नारायणी चैव त्रिशूलिन्यापि मालिनी अंबिका ह्लादिनी चैव 32 शक्तयो मताः। फालिनी भेदः वर्तते। जी स्वामी पालिनी मालिनी इति स्थाने पालिनी पालिनी जी स्वामी सत्यम्। आदौ षोडशशक्तयः परितः 32 तस्य अग्रे परितः 64 शक्तयः 64 शक्तीनाम् अविधानानि पिङ्गाक्षी पिङ्गलाक्षी विशालाक्षी पिङ्गलाक्षी विशालाक्षी समृद्धिर्बुद्धिरेव च श्रद्धा स्वाहा सदाख्या च माया भिख्या वसुंधरा
त्रिलोकधात्री गायत्री सावित्री त्रिदशेश्वरी सुरूपा बहुरूपा च स्कंदमाताच्युतप्रिया विमला सामला चैव अरुणी वारुणी तथा प्रकृतिर्विकृतिः सृष्टिः स्थितिः संहृतिरेव च संध्या माता सती हंसी मर्दिका वज्रिका परा देवमाता भगवती देवकी कमलाथना त्रिमुखी सप्तमुख्यौ च सुरासुरविमर्दिनी फुलम्बोष्ठार्ध्वकेश्यौ च बहुशिष्णावृकोदरी रथरेख्या वया चैव शशिरेखा तथा परा पुनर्गगनवेगाख्या वेगा च पवनादिका भूयो भुवनमालाख्या तथैव मदनातुरा तत्र अनङ्गानङ्गमदन पाला इति पाठभेदः वर्तते। भूयो भुवनपालाख्या तथैव मदनातुरा भूयङ्गानङ्गमालाख्या पाला तथैव मदनातुरा अनङ्गानङ्गमदना भूयाश्चानङ्गमेखला अनङ्गकुटुमा विश्वरूपा सुरभयङ्करी अक्षोभ्या सत्यवादिन्यौ वज्ररूपा शुचिव्रता वरदा चैव वागीशी चतुष्षष्टिप्रकीर्तिताः। तो चतुष्षष्टि आदौ षोडश तदन अष्टौ षोडश द्वात्रिंशत् चतुष्षष्टि एतासां शक्तीनाम् अर्चनां विधाय तस्य मध्ये स्थापितेन कलशेन इष्ट्वा यथोक्तमिति तं कलशं निजं वा पुत्रं तथाप्तमपि शिष्यमथाभिषिञ्चेत्। यथोक्तविधिना कलशं संस्थाप्य स्वपुत्रम् आप्तं नाम यः शिष्यलक्षणसम्पन्नः अभिषिच्यः यद्वा आस्तिक्ययुक्तं सत्यरतं वदान्यं विप्रप्रियं कुलकरं नृपोत्तमं राजानम् अभिषिञ्चेत्। सत्य कीदृशं राजानं सत्यरतं यः सत्यप्रतिष्ठः राजा और यः वदान्यः दानशीलः दानशूरः यः विप्रप्रियं ब्रह्मण्यः और किं कुलकरं नाम यः अनपत्ये सति राजानम् अपि न अभिषिञ्चेत्। यस्य राज्ञः कुलं प्रवृत्तम् अग्रे प्रसृतं तादृशं राजानम् अभिषिञ्चेत्। और आस्तिक्ययुक्तं सत्यव्रतं स्वपुत्रम् आप्तपुरुषं यद्वा शिष्यम् और राजानम् उक्तलक्षणसम्पन्नं राजानं तेन कलशोदकेन तेन अभिषेकं कुर्यात्। श्रवणं जी शांत अग्रे द्वादशगुणितयन्त्रे देव्याः पूजा फलानि। अत्र द्वादशगुणितयन्त्रे पूजायाः फलं किम् इति अग्रे पठ्यताम्। विधानमेतत् सकलार्थसिद्धिकरम् विधानमेतत् सकलार्थसिद्धिकरं परं पावनं मिन्दिरादं आयुःप्रदं वश्यकरं रिपूणां भुक्तिप्रदं मुक्तिफलप्रदं च आशाङ्कुशमध्यगया शक्त्याथ जपार्चनहुतादियुतं वक्षे यन्त्रविधानं त्रैलोक्यप्राभृतया मानमिदम् अष्टाशातार्गल अष्टाशातार्गला विरहलय वरयूता च पूर्वपाश्चात्यषट्कं कोष्ठोद्यत युगयुगलाष्टाक्षराख्यं बहिश्च मायोपेतात्मयुग्मस्वर मिलित लसत्केशरं साष्टपत्रं पद्मं तन्मध्यपङ्क्तित्रितयपरिलसत्पाशशक्त्यङ्कुशार्णम्। विधानं घटार्गलयन्त्रं भवति भुवनेश्वर्याः तस्य निर्माणविधिः अस्मिन् निगृहीतं वर्तते 28तमे तस्मिन् सर्वादौ मध्ये शक्ति अंकुशारणं पाशः भवति आम् शक्तिः भवति हृल्लेखा अंकुशः भवति क्रोम सर्वादौ मध्ये किं लिख्यते आम् ह्रीं क्रोम तन्मध्यपङ्क्तित्रितयपरिलसत् अष्टपत्रं तस्य बहितः अष्टपत्रं तस्मिन् युग्मस्वरमिलितस्तत्केसरं युग्मस्वरम् अ आ इ उ ऊ रि रि मायोपेत ह्रीं अ आ ह्रीं अ आ इ द्वि कृत्वा अष्टपत्रेषु षोडशस्वराणि लिख्यन्ते। कोष्ठोद्यतस्वाङ्गसाष्टाक्षरयुतयुगला अष्टाक्षराख्यं बहिश्च। तो एवं अष्टाक्षराक्षं तत्र अष्टाक्षर युग अष्टाक्षर युग कति भवति 16 तस्य द्विगुणितं कति भवति अक्षर युगल अष्टाक्षराख्यं बहि
कोष्ठोद्यत् तत्र षट् कोष्ठानि निर्मीयन्ते घटार्गलमन्त्रे यन्त्रे। तो अष्टाशा अष्टाशात् अर्गल आविर हलयवरयुता अचपूर्व पाश्चात्य षटकम् ओष्ठोद्यत स्वांग साष्टाक्षर युगला अष्टराक्षाख्यम वहि। तो एवं इति मातृकाक्षराणां तन्त्र यरलवानां हलयवराणां तदनन्तरं युगलष्टाक्षराणां माया इत्येन सम्पुटिताः मायोपेत स्वराणां द्विद्वि कृत्वा स्वराणां तत्र अष्टपत्रेषु लिखित्वा मध्यपत्रे आम् और क्रोम इति पुटिता हरिल्लेखां लिखेत्। अस्य नाम भवति घटार्गलयन्त्रम्। पाशाङ्कुशावृतमनुप्रतिलोमकैश्च वर्णैः सरोजपुटितेन घटेन चापि आवीतमिष्टफलभद्रघटं तदेतत् यन्त्रोत्तमं त्वमिति यन्त्रोत्तमं तु इति घटार्गलनामधेयम्। इदानीं घटार्गलयन्त्रस्य इति नामधेयस्य यन्त्रोत्तमस्य निरूपणम् अग्रे भविष्यति। तत् श्वः अध्येष्यामः। ओम नमोऽहं पदार्थाय लोकानां सिद्धिहेतवे सच्चिदानन्दरूपाय शिवाय परमात्मने। ओम नमः शिवाय सततं पंचकृत्य विधायिने चिदानन्दघनस्वात्मा परमार्थावभासिने। प्रणम्यन्ते स्वामी चरण नारायण श्री चरणेषु प्रणामः। नारायण।